सर्वेषां ज्येष्ठानां कार्यकर्तॄणां सादरं वन्दनानि। अत्र वयं विभिन्नेषु सत्रेषु संस्कृतभारत्याः कार्यं कथं विकसितं, कथम् अग्रे अग्रे गच्छत् अस्ति इति विभिन्नसत्रेषु भिन्नभिन्नरीत्या वयं चर्चां कृतवन्तः। तथा अग्रे कथं गन्तव्यम् अस्मिन् विषये अपि केचन विचाराः अत्र अस्माकं पुरतः आगताः अपि सन्ति। संस्कृतभारती 1980तमे वर्षे सम्भाषणशिबिरद्वारा यत् कार्यम् आरब्धम्, अद्य 27 देशेषु एतद् कार्यं प्रसृतम् अस्ति। तस्य अपि संक्षिप्तं किञ्चित् विवरणं वयं वृत्तरूपेण दृष्टवन्तः। कार्यं कियत्पर्यन्तं करणीयं, कार्यस्य समाप्तिः कदा, अस्मिन् कदापि समाप्तिः नास्ति। अग्रे अग्रे गन्तव्यं, समाप्तिः तदा भविष्यति यदा सः स्वप्नः साक्षात्कृतः भविष्यति। अस्माकं यत् चिन्तनम्, अस्माकम् अन्तरङ्गे भारतस्य यत् चैतन्यं, तस्य विकासः तद् समग्रविश्वे कदा प्रसृतं भविष्यति, तावत्पर्यन्तं तु कार्यं करणीयमेव। तर्हि तस्य कालः तु तथा निश्चितः निश्चेतुं शक्यते। परन्तु यदा एकमनुष्यस्य जीवने जन्म भवति, तथा केचन संस्काराः भवन्ति, नामकरणसंस्कारः, अन्नप्राशनम्, एवं प्रकारेण केचन संस्काराः, तेषु सन्दर्भेषु किञ्चित् विशेषरीत्या गृहे समाजे अपि कार्यक्रमाः अपि भवन्ति। तया रीत्या संस्कृतभारत्याः कार्य आरम्भस्य 50 वर्षाणि समीपकाले आगच्छति। 2031तमे वर्षे अस्माकं यत् कार्यं प्रचलति तस्य 50 वर्षाणि भवन्ति। किं 50 वर्षेषु किम् अस्माभिः साधितम्, अग्रे किं साधनीयम् इति विषये कथम् अस्माभिः चिन्तनीयं, तया रीत्या कार्यकर्तारः विभिन्नसन्दर्भेषु चर्चां कृतवन्तः। अस्माकं सर्वेषां स्वप्नाः ये सन्ति, सम्भाषणतः शास्त्रपर्यन्तम्। अत्र संस्कृतभारतीयज्ञानपरम्परा तथा संस्कृतकुटुम्बमेलनम् इति एतस्य अधिवेशनस्य वयं लक्ष्यरूपेण विषयस्य चयनं कृतवन्तः। किमर्थम्? अत्र माननीय सोनिमहोदयः तथा दत्तात्रेयमहोदयः अन्ये अपि तं विषयमपि प्रतिपादितवन्तः। अस्माकं जीवनम् एतादृशम् आसीत्, एवं भवितव्यं, तस्य एक मार्गदर्शनम् एतेषां कार्याणाम् उद्देश्यमासीत्। तया रीत्या अग्रे किं किं साधनीयं, कथं गन्तव्यम् इत्यत्र किञ्चित् वयम् अत्र पश्यामः। एतत् सर्वमपि कार्यं कार्यत्रयेण अथवा क्रियात्रयेण साधनीयं, साधितमपि। तद् किम् इत्युक्ते तपश्च स्वाध्याय प्रवचने च। अस्माकं ऋषिवर्याणाम् एषा उक्तिः। यत्किमपि कार्यं भवतु, तस्य प्रवृद्धिनिमित्तं, वर्धनाय, विकासाय, साफल्याय एतानि एव कार्याणि सन्ति। तपसा यत् तप्तं भवति, यत् ऊर्जसंरक्षणं भवति, तस्य शक्त्या, तस्य पोषणाय स्वाध्यायः, अनन्तरं तस्य प्रचारः, प्रवचनम्। एतेन माध्यमेन एतद् कार्यम् अग्रे गच्छदस्ति, गन्तव्यमपि अस्ति। तदर्थम् अस्माकं कार्याणि कानि वयं चिन्तितवन्तः। संस्कृतभारत्याः मूलकार्यं किं? पठनं पाठनं।
केवलं पठनं पाठनं न, तदर्थं या रचना आवश्यकी समाजस्य सङ्घटनम्। अतः एतद् कार्यत्रयम् अस्माकं मुख्यम् अस्ति। पठनं करणीयं, पाठनं करणीयं, येन सङ्घटनं रचनीयं। तर्हि पठनपाठनम् इत्युक्ते किं वयं चर्चितवन्तः। प्रतिदिनं गीताश्लोकद्वयं पठनीयम्, अस्य वर्षस्य एकं लक्ष्यरूपेण। तदा एकवर्षाभ्यन्तरे समग्रगीतायाः एक आवृत्तिपठनं भविष्यति। एवं प्रतिवर्षं नूतनं तादृशग्रन्थानाम् अध्ययनं वयं कुर्मः, येन या ज्ञानराशिः अस्माभिः सङ्गृहीता तस्य पुनराविष्कारः, समाजजीवने तस्य संयोजनं भविष्यति। द्वितीयं पाठनं, कार्यकर्तारः आवश्यकाः। कार्याणि साधनीयानि बहूनि सन्ति, गन्तव्यः मार्गः सुदूरः अपि अस्ति। तत्र गन्तव्यं चेत् तपोनिष्ठानां कार्यकर्तॄणाम् आवश्यकता अस्ति। तदर्थं पाठनं करणीयं। केवलं शास्त्राणां पाठनं, भाषायाः पाठनं न, कथं कार्यं करणीयं तदपि पाठनीयम्। अत्र आरम्भे जगद्गुरु माता अमृतानन्ददेव्याः एकः सन्देशः आसीत्, जगद्गुरूणामपि सन्देशः आसीत्। तत्र विषयद्वयं विशेषतया तैः प्रतिपादितम्। अस्माभिः एषा भाषा उपासनया स्वीकरणीया। अत्यन्तं विनयेन समाजः गन्तव्यः, समाजः अस्माभिः सह आनेतव्यः। संस्कृतम् एकस्मिन् काले यथा समाजे, समग्रसमाजे व्याप्तम् आसीत्, तथा पुनरपि आनेतव्यं। तद् कार्यं केवलं सर्वकारस्य नियमेन, विश्वविद्यालयानां योजनेन न भवति। संस्कृतज्ञानं विशालहृदयेन तादृशतपसा एव तद् साधयितुं शक्यते। अतः तादृशानि कार्याणि अन्येषां कार्यकर्तॄणां वर्धनदृष्ट्या अस्माभिः पाठनीयं। तदेव पाठनम्। अनन्तरं सङ्घटनम्। इदानीं प्रतिवर्षम् अस्माकं प्रशिक्षणवर्गादिषु बहवः कार्यकर्तारः प्रशिक्षिताः भवन्ति, परन्तु ते तत्र तत्र संलग्नाः, तत्र विकीर्णाः अपि सन्ति। तेषाम् एकत्रीकरणं करणीयं। तथा सङ्घटनस्वरूपमिति रूपेण वयं चिन्तितवन्तः साप्ताहिकमेलनं। सप्ताहे एकघण्टा अस्माभिः स्वस्य स्वस्य स्थाने मेलनीयं। तत्र यदा ह्यः वयं प्रातःकाले क्रीडोत्सवं कृतवन्तः, क्रीडाः आवश्यकाः, परन्तु क्रीडाः अपि संस्कृतेन करणीयाः। किञ्चित् व्यायामः करणीयः, अध्ययनं करणीयं, चर्चा करणीया, योजना करणीया। एतत् यदा कदापि न, निरन्तरजीवने आवश्यकं, प्रतिदिनम् आवश्यकं। परन्तु प्रतिदिनं तथा कर्तुं कदाचित् समयः न अनुमन्येत। अतः सप्ताहे एकहोरा सर्वेपि कार्यकर्तारः स्वस्य स्वस्य स्थाने तथा मिलामः, तथा अग्रे अग्रे अस्माकं चिन्तनं कृत्वा गच्छामः। तथैव प्रतिजनपदम् एकं पठनकेन्द्रं भवेत्। पठनकेन्द्रं नाम विविध आयामाः सन्ति। वयम् अत्र चर्चां कृतवन्तः। गीताशिक्षणकेन्द्रम् अस्ति, पत्राचारशिक्षणयोजना अस्ति, श्लोकोच्चारणकेन्द्रम् अस्ति। एतत् सर्वमपि जनपदे एकस्मिन् केन्द्रे निरन्तरं चलेत्। तद् केन्द्रं कोऽपि विद्यालयः स्यात्, कोऽपि महाविद्यालयः स्यात्, ग्रन्थालयः स्यात्, किमपि स्यात्। यथा एतद् किमर्थं करणीयम् अग्रे अपि वयं पश्यामः। तथैव प्रान्ते एक प्रशिक्षणकेन्द्रं, प्रतिप्रान्तम् एकं प्रशिक्षणकेन्द्रं भवेत्। तदर्थं साधनानि आवश्यकानि। तदर्थं किं करणीयं? सम्पर्कः करणीयः। सम्पर्कः केषां? तद्विषयेपि वयं जानीमः। प्रभाविजनाः सन्ति, प्रशासनिकव्यवस्था अस्ति, व्यवसायिनः सन्ति, वैद्याः सन्ति, पत्रकाः, एवं समाजस्य नानाविधसमूहाः। तत्र संस्कृतं नीत्वा अस्माभिः गन्तव्यम्। अत्रापि यथा ज्ञानपरम्परा उपासकानां वयं दर्शनं प्राप्तवन्तः। पाककला
पाकं करोति, परन्तु तत्रापि भारतीया एका दृष्टिः अस्ति. सा दृष्टिः वर्धनीया, तस्य विस्तारः करणीयः, समाजव्याप्तं करणीयम्. एवं करणीयं चेत् तत्तत् क्षेत्रे ये निष्णाताः तज्ञाः प्रभाविनः सन्ति तेषां सम्पर्कः करणीयः, ते कार्येण सह योजनीयः. तदर्थं तथा व्यापकसम्पर्कः करणीयः. तथा कार्यं कर्तुं कार्यकर्तारः आवश्यकः. कार्यकर्तारः अपि चतुर्विधाः, विशेषतया चतुर्षु स्तरेषु विद्यमानाः अपेक्षिताः. विस्तारकाः, पूर्णकालिकाः आवश्यकाः. तदर्थं महाविद्यालयेषु विशेषसम्पर्कः करणीयः. तत्र सम्पर्कं कृत्वा ततः नूतनाः विस्तारकरूपेण तथा पूर्णकालिकरूपेण समर्पितजीवनं कर्तुम् आगमिष्यन्ति. अस्माभिः किञ्चित् सज्जतां कृत्वा अग्रे गच्छामः, पर्याप्तं. कारणं स्पर्शमणि इति वयं जानीमः. तादृशशक्तिः यस्य स्पर्शः भवति तथा तेषु अपि तादृशसामर्थ्यं जनयितुं शक्तिः अस्माकं कार्यकर्तृषु अस्ति. सः विश्वासः, सः आत्मविश्वासः अस्ति. तेन बलेन वयं महाविद्यालयेषु यूनां मध्ये सर्वं गच्छामः, तैः सह जीवामः. ततः एवं विस्तारकाः सर्वं अधिकसङ्ख्यया प्राप्तव्यः. तद् केवलं न पर्याप्तं. केचन शास्त्रोपासनां कर्तुम् अग्रे आगच्छेयुः. यथा देवदत्तपाटिल् महोदय सदृशाः वयं जानीमः, युववयसि एव एतादृशम् एकं सङ्कल्पं स्वीकृत्य स्वजीवनं तदर्थं समर्पितवन्तः. तादृशी एका परम्परा अपि अनिवार्या. अतः शास्त्रपठितारः अपि अपेक्षिताः. तदर्थम् एतादृशकार्याणि सम्यक् सञ्चालनीयानि चेत् उद्योगस्थाने विद्यमानाः आवश्यकाः, उद्योजकाः आवश्यकाः. नूतनक्षेत्रेषु एतत् चिन्तनं स्वीकृत्य कार्यं वर्धनीयं. तादृशरीत्या अपि युवकानाम् आवश्यकता अस्ति. एवं प्रकारेण अस्माकं या ज्ञानपरम्परा अस्ति, यथा महर्षि अरविन्देन उक्तं, भारतस्य एषा या ज्ञानपरम्परा सा मध्ये स्थगिता वर्तते. तस्याः प्रवाहस्य स्थगनस्य तद् बन्धनं भित्त्वा अग्रे सः प्रवाहः प्रसारणीयः, प्रवाहः कारणीयः, वर्धनीयः. तदर्थम् अस्माकं प्रयत्नः आवश्यकः. एतत् सर्वं साधनीयं चेत् कथम् अस्माकं तपोबलं वर्धनीयम् इत्युक्ते कानिचन कार्याणि अस्माकं पुरतः आगच्छन्ति. तपः इति कथनेन न भवति. तत्र आचारप्रभवो धर्मः इति अस्ति. धर्मः अस्ति, तदर्थम् आचारः इत्युक्ते कार्याणि वयं जानीमः. तर्हि कानिचन कार्याणि अस्माभिः एवं स्वीकरणीयानि. यथा आकाशवाणीद्वारा प्रतिदिनं वार्ताप्रेषणं, संस्कृतवार्ताप्रेषणं प्रचलति. अहम् एकं प्रश्नं प्रष्टुमिच्छामि. अस्मासु कति जनाः आकाशवाणी संस्कृतवार्ताः प्रतिदिनं अथवा यदा कदापि वा वयं शृणुमः, तादृशाः कति जनाः सन्ति? बहवः. समीचीनम्. अस्माकं कार्यं तथा व्याप्तमस्ति. तथा सर्वे अपि प्रतिदिनम् आकाशवाणी वार्तां शृणुयुः. किमर्थं? कार्यद्वयम्. एकम्, एतादृशकार्यं ये कुर्वन्ति तेषां प्रेरणा करणीया. द्वितीयम्, एवं निरन्तरं श्रवणेन अस्माकम् अपि भाषा विकासः अपि भवति. तथा लेखनप्रशिक्षणं करणीयं, येन अस्माकं कार्यम् इदानीं प्रथमचरणद्वये अस्ति. श्रवणं, भाषणं. पठनं लेखनम् इति रूपेण कार्यम् अग्रे नेतव्यं. तदर्थं लेखनप्रशिक्षणम् इत्यादि कार्याणि अग्रे स्वीकरणीयानि. तथा स्वबलं वर्धनीयं. स्वभाषया हस्ताक्षरं करणीयं, संस्कृतेन अथवा स्वमातृभाषया वा. अस्माकम् अभिव्यञ्जनं यत् अस्ति हस्ताक्षरं तद् भवेत्. सम्भाषणं संस्कृतेन. तद् किमर्थम् एवं चिन्तनीयं भवति इत्युक्ते अस्माभिः तस्मिन् विषये इतोपि आग्रहः आवश्यकः इति भासते. अत्र कुटुम्बजनाः आगताः सन्ति.
कति कुटुम्बेषु संस्कृतमय वातावरणं वर्तते, तस्य सामर्थ्यं शक्ति इतोपि वर्धनीया। तया दृष्ट्या सम्भाषणम् इति एकव्रतरूपेण अग्रे इतोपि करणीयं। मम गृहं संस्कृतगृहं, गृहे संस्कृतपाठः, केवलं संस्कृतं न, तेन सह संस्कृतिः अपि योजनीयाः। तथा पूर्वं चिन्तितं भगवद्गीतायाः प्रतिदिनं श्लोकद्वयं, केवलं तद् नास्ति, ज्ञानपरम्परायाः अनुसरणं। ज्ञानपरम्परा इत्युक्ते यथा अत्रापि वयं दृष्टवन्तः, एतानि सर्वाणि कार्याणि परम्परया एकैकस्य कुटुम्बस्य एकं कर्तव्यम्, एकः आचारः, एक ज्ञाननिधिः आसीत्। सा निधि ते अक्षुण्णं रक्षितवन्तः। तेन तद् अधुना अपि लोहतः दर्पणस्य निर्माणं, शरीरं जीर्णं भवति, परन्तु तस्य नवचैतन्यं दातुम् एका प्रक्रिया अस्माकं शास्त्रेषु अस्ति, तस्य कला एवं सर्वमपि वयं जानीमः। अतः तादृशम् अस्माकं गृहस्य या परम्परा अस्ति तस्य अनुसरणं करणीयं। मम साप्ताहिकमेलनं, प्रत्येकं कार्यकर्तुः साप्ताहिकमेलनं भवेत्। जनगणना एकः विषयः कदाचित् गतदिने क्षेत्रगोष्ठीषु चर्चा जाता एव स्यात्, अग्रे आगमिष्यति जनगणना। तत्र संस्कृतस्य योग्यरूपेण प्रकटनं स्यात्, तदर्थं तत्र काचित् व्यवस्था तु कृता अस्ति, तस्य सम्यक् उपयोगः अस्माभिः करणीया, तदर्थं व्यापक योजना अपि करणीया। तथा शिक्षकप्रशिक्षणं, संस्कृतेन पाठनं, तस्मिन् विषये इतोपि वेगः शक्तिः वर्धनीया, तदर्थम् एवं करणीयम्। एतत् सर्वं कर्तुम् अस्माकं कार्यक्षेत्रमस्ति, समाजः अस्ति, गृहमस्ति, महाविद्यालयः अस्ति, विश्वविद्यालयः अस्ति, गुरुकुलानि सन्ति। अत्र सर्वत्र एतानि कार्याणि निरन्तरं यथा चलेत् तथा अस्माकं योजना भवेत्। एतदर्थं कार्यविस्तारः करणीयः। कुत्र? तदपि एतदेव अस्ति। ग्रामेषु अस्मिन् वर्षे विशिष्य वयं महाविद्यालयकार्यस्य किञ्चित् आग्रहं कृतवन्तः। अतः महाविद्यालयेषु सर्वत्र भागद्वये ये तत्र शिक्षकाः सन्ति तेषामपि योग्यरचना, छात्राणामपि सम्पर्कः, तेषामपि प्रशिक्षणम् इत्यादिरूपेण रचना, येन तेषां सज्जता, अग्रे गमनार्थं योजना। तथा मठमन्दिराणां कार्यम्, अत्र यथा श्रीराम महोदयः अत्रत्य परिचयं कारयन् उक्तवान्, यथा वयं चिन्तयामः ततोप्यधिक विचारेण, इच्छया अत्र मातुः आश्रमस्य ये सन्यासिनः, अन्ये कर्मकते योजकाः सन्ति, ते सर्वे कृतवन्तः। किमर्थम्? अत्र सर्वेषु अपि आश्रमेषु, मठेषु, मन्दिरेषु संस्कृतं प्रति तादृशी इच्छा अस्ति। तस्याः इच्छाशक्तेः क्रियाशक्तिरूपेण परिवर्तनं करणीयं। तदर्थम् अस्माकं व्यापकसम्पर्कः मठमन्दिरादिषु आवश्यकं। तथा दूरे विद्यमानानां शिक्षणं करणीयम्। ई शिक्षणव्यवस्था, आन्लैन् शिक्षणव्यवस्था, तस्य चिन्तनमपि क्रियमाणमस्ति। सम्भाषणं, तथैव विविधशास्त्राणां परिचयम्, एवं क्रमेण आन्लैन् शिक्षायाः एक विशेषरचना करणीया। यथा शिबिर अभियानरूपेण एव अस्माकं कार्यं पूर्वम् अत्र आरब्धं बेङ्गलूरे, ततः काशी अभियानं, दिल्ली अभियानम्, एवं रूपेण कार्यं व्याप्तम्। इदानीम् अपि तस्य एका शक्तिः अस्ति। सर्वत्र जनपदेषु, ग्रामेषु, प्रान्तेषु विविधसङ्ख्यया प्रतिवर्षं सम्भाषणशिबिर अभियानं करणीयं। पत्राचारमाध्यमेन यत् शिक्षणमस्ति, तेन सम्भाषणशिबिरं ये आगच्छन्ति तेषां भाषास्तरः वर्धनीयः। तया रीत्या योग्यः एकः पाठ्यक्रमः। एकया दृष्ट्या पश्यामः चेत् संस्कृतज्ञानवर्धनं केवलं न, कार्यस्य अपि सर्वविधदृढीकरणम्, आर्थिकी व्यवस्था भवतु, कार्यालयव्यवस्था भवतु, सम्पर्कव्यवस्था भवतु, एतत् सर्वमपि साधयितुं समर्था अस्ति पत्राचारशिक्षणयोजना। तस्य
व्यापकरूपेण प्रचारः व्यवस्थितरूपेण वर्धनम् अपि करणीयं। तथा पञ्च आयामाः विशिष्य पत्राचारशिक्षणात्मकरीत्या यत् अस्ति तेषां सर्वेषामपि व्यवस्थितरूपेण कार्ययोजनं तथा प्रशिक्षणं तथा गीताशिक्षणकेन्द्रं पत्राचारशिक्षणयोजना बालानां कृते बालकेन्द्रं संस्कृतगृहम् एतादृशकार्येषु विशेष अवधानं कृत्वा कार्यं करणीयम्। एतत् सर्वं कृत्वा अस्माकं किञ्चित् परिणामः दर्शनीयः। तदर्थं किञ्चित् अस्माकं पुरतः 6 वर्षाणाम् अनन्तरं केचन आदर्शाः उपस्थापनीयाः। इदानीं संस्कृतेन सम्भाषणं तद् परिचितः अस्ति एव। संस्कृतग्रामः इति अस्ति, तत्र इदानीं 5-6 ग्रामाः सन्ति। ततः झिरीतः तथा अस्सां मणिपुरतः अपि केचन अत्र समागताः अपि सन्ति। किं वयम् आगामिषु 6 वर्षेषु तादृश केचन आदर्शाः, केचन ग्रामाः, संस्कृतग्रामाः, सर्वत्र ग्रामाः इति भवितुं न शक्नुयाम, कर्तुं न शक्नुयाम। तर्हि संस्कृतवीथि, संस्कृतसंस्थाः, काश्चन संस्था अस्ति, विद्यालयः भवतु, अन्यकार्यालयः भवतु, आश्रमः भवतु, तत्र निरन्तरं संस्कृतेन व्यवहारः अस्ति भवति। तत्र कोऽपि गच्छति चेत् तस्य अनुभूतिः भवति। तादृशरीत्या किञ्चित् रचना योजना करणीया। तथा 50 व्युत्पन्नानां योजना निर्माणं प्रतिराज्यं। कारणम् एतत् सर्वं साधनीयं चेत् भाषाशुद्धिः, एतादृशविषयेषु शोधादिकार्यं सर्वं करणीयम् इत्युक्ते व्युत्पन्नानाम् आवश्यकता अस्ति। प्रतिराज्यं 50 न्यूनातिन्यूनं, कारणं 50 वर्षाणि समाप्तानि भवन्ति, प्रतिराज्यं 50 व्युत्पन्नाः कार्यकर्तारः निर्मातव्याः। एवं सर्वं कृत्वा अस्माभिः व्यवस्थापरिवर्तनं यत् करणीयम्। अद्य समग्रे विश्वे विशिष्य भारते यदा आत्मनिर्भरभारतम् इति दिशि समाजः गच्छति, तत्र संस्कृतज्ञानम् अस्माकं यत् कर्तव्यम्। यथा चिक्रोडः रामसेतुनिर्माणे रामस्य महाकार्ये चिक्रोडस्य पात्रं निरूढवान्, तथा संस्कृतज्ञानम् अस्माकं यत् पात्रमस्ति तस्य निर्वहणार्थम् अस्माकं सज्जता कार्य। तद् किम्? एकमस्ति अन्यसंस्थाभिः सह कार्यकरणं। विविधाः संस्थाः सन्ति, सार्वकारीयाः स्युः, निजसंस्थाः स्युः, सर्वैः सह मिलित्वा गन्तव्यं। तदा ते सर्वे संस्कृतं स्वीकुर्वन्ति, तदा तस्य कदाचित् तस्य प्राप्तिः, तस्य रीच् यदा वयं चिन्तयामः ततोपि अधिकं भविष्यति। तदा सर्वेषां योजनेन तद् साधयितुं शक्यते। तादृशयोजना राष्ट्रीयशिक्षानीति, तत्र अरुणतः केजितः 5मी कक्षापर्यन्तं संस्कृतं पाठयितुं शक्यते इति अस्ति व्यवस्था। तदर्थं योजना, शिक्षकाणां निर्माणं, सम्पर्कं कृत्वा शिक्षकाणां योजनम्, एतादृशरूपेण तद् कार्यं करणीयं। तथा मम भाषा संस्कृतं, मम स्थाने संस्कृतम्। अस्माकं सर्वेषामपि कार्यकर्तॄणां कार्यं मम स्थाने एतद् कार्यं कथं वर्धनीयम् इति। तत्सर्वं साधनं यथा एतस्य सर्वस्यापि यथा वयं योजनं कुर्मः जीवने, तथा जीवने अपि परिवर्तनम् आगच्छेत्। तदर्थं 5 परिवर्तनानि इति यः विचारः सङ्घद्वारा अस्माकं समाजस्य पुरतः उपस्थापितः, तस्य सम्यक् आचरणम् अस्माभिः अपि सर्वैः कार्यकर्तृभिः करणीयं। समाजस्य सर्वेषां योजनं, समरसता, पर्यावरणस्य संरक्षणं, तथा स्वविचारस्य जीवने आनयनं, तस्य प्रसारः, तथैव कुटुम्बे अस्माकं कुटुम्बचिन्तनं, तदर्थं वर्धनं, तया रीत्या चिन्तनानि, कुटुम्बप्रबोधनं, तथैव एतत् सर्वं
सन्दर्भे यदा कदापि करणं न जीवनस्य स्वभावः भवेत् अस्माकं कर्तव्यं किम् अस्ति तथा नागरिक कर्तव्यम् इति अथवा नागरिकबोधः एतादृश पञ्चकार्याणि यानि यस्य महतः प्रवाहस्य अङ्गरूपेण योजितः अस्ति तस्मिन् प्रवाहे वयं सर्वेपि मिलित्वा अस्माकं पात्रं सम्यक् रूपेण निर्वहन्तः अग्रे अग्रे गच्छामः। एषा अस्माकं सामान्य एका योजना अग्रिम 6 वर्षाणां सामान्यतया एक स्थूलरूपेण एतेषु अंशेषु अस्माकं विशेषचिन्तनं भवेत्। अग्रिम 3 वर्षेषु विशिष्य यद् चिन्तनम् अत्र कृतं अस्माकं परम्परा संस्कृतकुटुम्बं साप्ताहिकमेलनं पठनं पाठनम् एतेषु विषयेषु विशेष अवधानं कृत्वा वयम् अग्रे गच्छामः। अस्मिन् विषये विस्तरेण चिन्तनं योजना इत्यादिकं प्रान्ते प्रान्ते स्थाने स्थाने अपि कार्यकर्तारः वयम् उपविश्य कुर्मः। तदा समग्रचिन्तनस्य योजनायाः क्रियान्वयनस्य परिणामरूपेण अवश्यम् अस्माकं स्वप्नः साक्षात्कृतः भवेत्। तदर्थं यथा अत्र वयं दृष्टवन्तः तथा एकं केवलम् उल्लेखं कर्तुम् इच्छामि कथं समाजः अस्माभिः सह अस्ति इति। स्वामिनः अत्र वयं चिन्तितवन्तः कार्यम् आरब्धवन्तः यदा सर्वं सज्जता प्रचलति अन्तिमदिनेषु स्वामिनः आगत्य पृष्टवन्तः कथं चलति सर्वमस्ति इति। तेन सह किमपि अत्यावश्यकं यत्किमपि करणीयं भवति किमपि आवश्यकता धनस्य भवति वा इत्युक्ते ते कियत् चिन्तयन्ति। व्यवस्थाः कल्पिताः सर्वविधकार्याणि कुर्वन्ति वयम् अस्माकं कर्तव्यम् अस्माभिः एव करणीयं परन्तु समाजः तथा सिद्धः अस्ति। एवं सर्वैः सह सर्वेषां तादृश मनः सङ्कल्पः यः अस्ति तद् सर्वमपि सत्यसङ्कल्पः यः अस्ति तद् स्वीकृत्य अग्रे गन्तुं वयं यत्नं कुर्मः। अवश्यम् अस्माकं परम्परायाः अनुग्रहः अस्ति एव इति विश्वासेन अग्रे गच्छामः। सर्वेषां सादरं वन्दनानि।